कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं दशमस्कन्धः पूर्वार्धः अथ प्रथमोऽध्यायः। राजोवाच कथितो वंशविस्तारो भवता सोमसूर्ययो राज्ञां चोभयवंशानां चरितं परमाद्भुतं यदोश्च धर्मशीलस्य नितरां मुनिसत्तम यत्रांशेनावतीर्णस्य विष्णुर्वीर्याणि शंसनः अवतीर्य यदोर्वंशे भगवान् भूतभावनः कृतवान् यानि विश्वात्मा तानि नो वद विस्तरात्। निवृत्ततर्षैरुपगीयमानात् भवौषधाश्रोतमनोभिरामात् कौत्तमश्लोकगुणानुवादात् पुमान् विरज्येत विना पशुघ्नात्। पितामहा मे समरे मरञ्जयै देवव्रताद्यातिरथैस्तिमिङ्गलैः दुरत्ययं कौरवसैन्यसागरं कृत्वा तरन्वत्सपदं स्म यत्प्लवाः। द्रोण्यस्त्रविप्लुष्टमिदं मदङ्गं सन्तानबीजं कुरु पाण्डवानां जुगोपकुक्षिं गत आत्तचक्रो मातोश्च मेयः शरणं गतायाः। वीर्याणि तस्याखिलदेहभाजाम् अन्तर्बहिपूरुषकालरूपैः प्रयच्छतो मृत्युमुतामृतं च मायामनुष्यस्य वदस्व विद्वन्। रोहिण्यास्तनय प्रोक्तो रामशङ्कर्षणस्त्वया देवक्या गर्भसम्बन्धः कुतो देहान्तरं विना। कस्मान्मुकुन्दो भगवान् पितुर्गेहाद्व्रजं गतः क्व वासं ज्ञातिभिः सार्धं कृतवान् सात्वतां पतिः। व्रजे वसन् किमकरोन् मधुपुर्यां च केशवः भ्रातरं चावधीत्कंशं मातुर्धातदर्हणं। देहं मानुष्यमाश्रित्य कतिवर्षाणि विष्णुभिः यदुपुर्यां सहावासीत् प्रत्न्यः कृत्य भवन् प्रभुः। एतदन्यच्च सर्वं मे मुने कृष्ण विचेष्टितं वक्तुमर्हसि सर्वज्ञ श्रद्दधानाय विस्तृतं। नैषाति दुःसहा क्षुन्मां त्यक्तोदमपि बाधते पिबन्तं त्वन्मुखाम्बोजम् अच्युतं हरिकथामृतं। सूत उवाच एवं निशम्य भृगुनन्दनसाधुवादं वैयासकिः स भगवान्नथ विष्णुरातं प्रत्यर्च्य कृष्णचरितं कलिकल्मषघ्नं व्याहर्तुमारभत भागवत प्रधानः। श्रीशुक उवाच सम्यक् व्यवसिता बुद्धिस्तव राजर्षिसत्तम वासुदेवकथायां ते यज्जाता नैष्टिकी रतिः। वासुदेवकथाप्रश्नः पुरुषान् स्त्रीन् पुनातिः वक्तारं प्रच्छकं श्रोत्रींस् तत्पादसलिलं यथा भूमिद्रप्तनपव्याज दैत्यानीकशतायुतैः आक्रान्ता भूरिभारेण ब्रह्माणं शरणं ययौ। गौर्भूत्वा सुमुखी खिन्ना क्रन्दन्ती करुणं विभोः उपस्थितान्तिके तस्मै व्यसनं स्वमवोचत। ब्रह्मा तदुपधार्यार्थ सह देवैस्तया सह जगाम सत्रिनयनस्तीरं क्षीरपयोनिधेः। तत्र गत्वा जगन्नाथं देवदेवं वृषाकपिं पुरुषं पुरुषूक्तेन उपतस्थे समाहितः। गिरं समाधौ गगने समीरितां निशम्य वेधास्त्रिदशानुवाचः। गां पौरुषीं मे शृणुतामरा पुनर्
विधीयतामाशु तथैवमाचिरं पुरैव पुंसावृधतो धराज्वरो भवर्विरंशय्यदुषूपजन्यतां स यावदुर्व्याभरमीश्वरेश्वरः स्वकालशक्त्याक्षपयश्चरेद्भुवि। वसुदेव गृहे साक्षात् भगवान् पुरुषः परः जनिष्यते तत्प्रियार्थं सम्भवन्तु सुरश्रियः वासुदेवकलानन्तः सहस्रवदनश्वराट् अग्रतो भविता देवो हरे प्रियचिकीर्षया विष्णोर्माया भगवती यया सम्मोहितं जगत् आदिष्टा प्रभुणांशेन कार्यार्थे सम्भविष्यति। श्रीशुक उवाच इत्यादिश्यामरगणान् प्रजापतिपतिर्विभुः आश्वासस्य च महिं गीर्भिः स्वधाम परमं ययौ शूरसेनो यदुपतिर्मथुरामावसन् पुरीं माथुराशूरसेनस्य विषयान् बुभुजे पुरा राजधानी ततो साभूत् सर्वयादवभूभुजां मथुरा भगवान् यत्र नित्यं सन्निहितो हरिः तस्यां तु कर्हिषिच्छौरिर्वसुदेव क्रतोद्वः देवक्या सूर्यया सार्धं प्रयाणे रथमारुहत्। उग्रसेन श्रुतकंशः स्वसुप्रियचिकीर्षया रश्मीन् हयानां जग्राह रौक्मैरथशतैर्वृतः चतुःशतं पारिब्रह्मं गजानां हेममालिनाम् अश्वानामयुतं सार्धं रथानां च 63 दासीनां सुकुमारीणां 200 शमलं कृते दुहित्रे देवकप्रादात् याने दुहितवत्सलः शङ्खतूर्यमृदङ्गाश्च नेदुर्दुन्दुभयशमं प्रयाणप्रक्रमे तावत् वरवध्वोषु मङ्गलं कथिप्रगृहिणं कंसम् आभाष्याः शरीरवाक् अस्यास्त्वामष्टमो गर्भो हन्तायां वहसे बुध इत्युक्त स खलपापो भोजानां कुलपांशनः भगनिं हन्तुमारब्ध खड्गपाणिकचे गृहीत् तं जुगुप्सितकर्माणं नृशंसं निरपत्रपं वसुदेवो महाभाग उवाच परिशान्त्वयन्। वसुदेव उवाच श्लाघनीयगुणः शूरैर्भवान् भोजयशस्कर स कथं भगनिं हन्यात् स्त्रियमुद्वाह पर्वणि मृत्युर्जन्मवतां वीर देहेन सह जायते अद्य वाब्दशतान्ते वा मृत्युर्वै प्राणिनां ध्रुवः देहे पञ्चत्वमापन्ने देही कर्मानुगो वशः देहान्तरमनुप्राप्य प्राक्तनं त्यज्यते पपुः गजतिष्ठन्पदैकेन यथैवेकेन गच्छति यथा तृणजलूकैवं देही कर्मगतिं गतः स्वप्ने यथा पश्यति देहमीदृशं मनोरथेनाभिनिवेष्टचेतनः दृष्टश्रुताभ्यां मनसानुचिन्तयन् प्रपद्यते तत्किमपि अपश्मतिः यतो यतो धावति दैवनोदितं मनोविकारात्मकमापपञ्चषु गुणेषु माया रचितेषु देहसौ प्रपद्यमानः सहते न जायते ज्योतिर्यथैवोदकपार्थिवेश्वरः समीरवेगानुगतं विभाव्यते एवं स्वमाया रचितेष्वसौपमान् गुणेषु रागानुगतो विमुह्यति तस्मान्न कस्यचिद्द्रोहम् आचरेत् स तथाविदः आत्मनः क्षेममविच्छन् दोग्धुर्वै परतो भयम् एषा तवानुजा बाला कृपणा पुत्रिकोपमा हन्तुं नार्हसि कल्याणीम् इमां त्वं दीनवत्सलः। श्रीशुक उवाच एवं स सामभिर्भेदैर्बोध्यमानोऽपि दारुणः नान्यवर्तत कौरव्य पुरुषादाननुव्रतः निर्बन्धं तस्य तं ज्ञात्वा विचिन्त्यानकदुन्दुभिः प्राप्तं कालं प्रतिव्यूढम् इदं तत्रान्वपद्यत मृत्युर्बुद्धिमतापूह्यो यावद्बुद्धिबलोदयं यद्यशौ न निवर्तेत नापराधोऽस्ति देहिनः प्रदाय मृत्यवे पुत्रान् मोचये कृपणामिमां सुता मे यति जायेरन् मृत्युर्वा न म्रियेत चेत् धिपर्ययो वा किं न स्यात् गतिर्धातुर्दुरत्यया उपस्थितो निवर्तेत निवृतः पुनरापतेत् अग्निर्यथा दारुवियोगयोगयोर्
अदृष्टतोऽन्यन्ननिमित्तमस्ति एवं हि जन्तोरपि दुर्विभाव्यः शरीरसंयोगवियोगहेतुः एवं विमश्यतं पापं यावद् आत्मनिदर्शनं पूजयामास वै शौरिर्बहुमानपुरःसरं प्रसन्नवदनाम्भोजो नृशंसं निरपत्रपं मनसा दूयमानेन विहसन्निदमब्रवीत् वसुदेव उवाच न हस्यास्ते भयं सौम्य यद्वागाः शरीरिणी पुत्रान् समर्पयिष्येष्या यतस्ते भयमुत्थितं श्रीशुक उवाच स्वसुरवधान्यववृते कंशस्तद्वाक्यसारवेत् वसुदेवोऽपि तं प्रीतः प्रशस्य प्राविशद्गृहम् अथ काल उपावृत्ते देवकी सर्वदेवता पुत्रान् प्रशुशुवे चाष्टौ कन्यां चैवानुवत्सरं कीर्तिमन्तं प्रथमजं कंसायानकदुन्दुभिः अर्पयामास कृच्छ्रेण सोन्नतादितिविह्वलः किं दुःसहं नु साधूनां विदुषां किमपेक्षितं किमकार्यं कदर्याणां दुस्तजं किं धृतात्मनां दृष्टाशमत्वं तच्छौरैः सत्यै चैव व्यवस्थितं कंसतुष्टमना राजन् प्रहसन्निदमब्रवीत् प्रतियातु कुमारोऽयं न यस्मादस्ति मे भयम् अष्टमाद्युवयोर्गर्भान् मृत्युर्मे विहितः किल तथेति श्रुतमादाय ययावानकदुन्दुभिः नाव्यनन्दत तद्वाक्यम् अशतो विजितात्मनः नन्दाद्याय व्रजे गोपा यास्यामीशां च योषितः वृष्णयो वसुदेवाद्या देवक्याद्या यदुश्रियः सर्वे वै देवता प्राया उभयोरपि भारत ज्ञातयो बन्धुसहदो ये च कंसमनुव्रताः एतत् कंसाय भगवान् शंससाभ्येत नारदः भूमेर्भारायमाणानां दैत्यानां च वदुद्यमं ऋषेण विनिर्गमे कंसो यदुन्मत्वा सुरानिति देवक्या गर्वसम्भूतं विष्णुं च स्ववदं प्रति देवकीं वसुदेवं च निगय्य निगडैर्गृहे जातमहन्पुत्रं तयोरजनशङ्कया मातरं पितरं भ्रातॄन् सर्वांश्च सुहृदस्तथा ज्ञनन्ति यशुतपो लुब्धा राजा न प्रायशो भुवि आत्मानमिह सञ्जातं जानन् प्राग्विष्णुना हतं महासुरं कालनेमिं यदुवीशव्यरुध्यत उग्रसेनं च पितरं यदुभोजान्दकाधिपं स्वयं निगृह्य बुभुजे शूरसेनान् महाबलः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंसा संहितायां दशमस्कन्धे पूर्वार्धे श्रीकृष्ण अवतार उपक्रमे प्रथमोऽध्याय श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो